प्रातः स्मरामि भवभीतिहरं सुरेशं गङ्गाधरं वृषभवाहनमम्बिकेशम्। खट्वाङ्गशूलवरदा भयहस्तमीशं संसाररोगहरमौषधमद्वितीयम्। प्रातर्नमामि गिरिशं गिरिजार्धदेहं सर्गस्थितिप्रलयकारणमादिदेवं विश्वेश्वरं विजितविश्वमनोभिरामं संसाररोगहरमौषधमद्वितीयम्। प्रातर्भजामि शिवमेकमनन्तमाद्यं वेदान्तवेद्यमनघं पुरुषं महान्तं नामादिभेदरहितं षड्भावशून्यं संसाररोगहरमौषधमद्वितीयम्। संसाररोगहरमौषधमद्वितीयम्।